तिमिराणि न केवलं वचोभिः करुणापाङ्गविलोकितैश्च नॄणां हृदये प्रसरन्ति मर्दयन्तं भगवन्तं रमणं गुरुं नमामि। प्रसन्नानां गभीराणां वचसां देशिकेशितुः भावस्त्वत्कृपया चित्ते भासतां मम शारदे। श्रीगुरुभ्यो नमः। मया अद्य ब्रह्मसूत्रभाष्यस्य तृतीयाध्याये तृतीयपादे हान्यधिकरणमधिकृत्य केचन विचाराः उपस्थाप्यन्ते। मोक्षसाधनविवृतिः तृतीयाध्यायस्य प्रधानम् उद्देश्यं। तत्र तृतीयपादे परापरब्रह्म उपासनगुणसङ्कीर्तनं क्रियते। अत्र हान्यधिकरणे कः विषयः इत्युक्ते ब्रह्मवित्, अत्र विदिज्ञाने इति ज्ञानपदम् उपासनपर्यायं ब्रह्मविदित्वा इत्यस्य ब्रह्म उपास्य इत्यर्थः। कृतोपासनः ब्रह्मभावं प्राप्नोति। तत्र उपासनावसरे सः धर्मादिकम् आचरति। एवं कदाचित् अनिवार्यरूपेण अनवधानवशाद्वा मार्गे गमनसमये कृमिकीटादि पादप्रहाणेन अधर्मादिकमपि जायेत। तयोः पुण्यपापयोः नाशः कथं? तत्र अनुभवेनैव नाशः वक्तव्यः। तत्र विनाशः कथमुच्यते इत्यत्र एवं जिज्ञासायां सत्यां श्रुतिः एकत्र वक्ति। यथा हयः अश्वः रोमाणां विधवनं करोति, तदानीं अश्वशरीरात् स्वरोमादिकम् अपगच्छति। तद्वत् विद्वान् मुमुक्षुः यदा ब्रह्मभावं प्राप्नोति तदा अश्वरोमवत् तस्य पुण्यं पापं सर्वमपि नश्यति, परिपतितं भवति इति। तत्र श्रुतिः ताण्ड्यश्रुतिः अश्व इव रोमाणि विधूय पापं विधवनम् इत्युक्ते शेक् कम्पन्। यदा विधवनं करोति रोमाणि पतितं भवति भूमौ। यदा तद्वत् मुमुक्षुः यदा ब्रह्म ताण्ड्यश्रुतिः अश्व इव रोमाणि विधूय पापं चन्द्र इव राहोर्मुखात् प्रमुच्य धूत्वा शरीरम् अकृतं कृतात्मा ब्रह्मभावम् अभिसंभवामि इति ताण्ड्यश्रुतिः। एवम् आथर्वणिकानामपि श्रुतिः राहोर्मुखात् चन्द्रः निस्सरति, तद्वत् पुण्यपापं धूत्वा पुरुषः कृतात्मा भवति इति। ब्रह्मभावं प्राप्नोति, मोक्षं प्राप्नोति इत्यर्थः। पुण्यं पापं च सर्वथा नश्यति इति इत्याशयः। अपगच्छति, नश्यति इत्यपेक्षया अपगच्छति। ब्रह्मभाव प्राप्त्युत्तरम् आगच्छति अथवा पूर्वं यदा आत्मसाक्षात्कारं प्राप्नोति ततः परं तत् कथं वक्तव्यमिति पूर्वं कृतानां पुण्यानां पापानां च इदानीं का गतिः इति प्रश्ने इदं समाधानम् इत्युक्ते ब्रह्मभाव प्राप्त्युत्तरमेव पुण्यपापानां नाशः। ब्रह्मभाव इत्यनेन किं विवक्षितं? साक्षात्कारः। ब्रह्मभाव साक्षात्कारोत्तरं खलु एतत् सर्वं। विदेहमुक्तिः ब्रह्मभावः इति वक्तुं विदेहमुक्तिः अत्र ब्रह्मभावः। ततः पूर्वं तस्य सविधे विद्यमानं पुण्यं पापं कुत्र गच्छति, तस्य का स्थितिः इति वक्तव्यं खलु तत्। इत्युक्ते विना भोगं नैव नश्यति। एवं वेदान्तानुसारं ज्ञानी नैव खलु नश्यति, परन्तु अत्र गच्छति इति अग्रे आगच्छति। एकत्र श्रुतौ एवम् उच्यते अश्वरोमवत् परिपतितं भवति इति। अपरत्र आथर्वणिकानां श्रुतिरस्ति विद्वान् नामरूपाद् विमुक्तः परात् परं शरीरस्य विधवनं करोति। अत्र तु
केवलं दृष्टान्त इतः अपगच्छति विद्वान् नामरूपाद् विमुक्तः परात् परं पुरुषमुपैति दिव्यम् इति आथर्वणिकानां श्रुतिः। किन्तु अपरत्र श्रुतिरेव वक्ति यत् विदुषा ब्रह्मज्ञानिना कृतं पापं भवति तत् तस्य सुहृदः ये भवन्ति तेषां समीपे गच्छति इति। एवं ये तस्य द्वेषिणः भवन्ति तेषां सविधे तत्कृतं पापं गच्छति। तत्र ये भवन्ति तस्य उपरि येषां द्वेषः अस्ति। शाट्यायनि श्रुतिः तस्य पुत्रादायमुपयन्ति सुहृदः साधुकृत्यां द्विषन्तः पापकृत्याम् इति। एवं कौशीतकीश्रुतिः तत् सुकृतदुष्कृते विधूनुते तस्य प्रिया ज्ञातयः सुकृतमुपयन्त्यप्रिया दुष्कृतम् इति। अतः एवं रूपेण कुत्रचित् श्रुतौ विद्वत्कर्तृकं पुण्यपापयोः प्रहाणं सर्वथा हानमुक्तम्, अन्यत्र च हानम् अन्यैः तदुपादानम् एतद् उभयमुक्तम्, अपरत्र उपायनमात्रमुक्तम्, अन्ये तत् स्वीकुर्वन्ति विदुषः प्रियाः एवम् अप्रियाः तत्कृतं पुण्यं पापं च उपयन्ति इत्यस्ति। यत्र त्यागः हानम् उपादानम् एतदुभयमुक्तं तत्र तु किमपि न वक्तव्यमस्ति, हानमपि जायते उपायनमपि भवति इति। यत्र विधूननं नाम उपादानं मात्रमुक्तं अन्ये तत् स्वीकुर्वन्ति अन्ये तदुपयन्ति इति मात्रमुक्तं, तत्र अर्थादेव नाम हानं विना उपायनं न सम्भवति इत्यतः हानमपि सिद्ध्यति अर्थादेव। यत्र तु हानमात्रम् उक्तं तत्र अन्ये तत् स्वीकुर्वन्ति वा न वा, नाम उपायनम् इति उपसंहर्तव्यं न वा इति अयमेव संशयः। तत्र उच्यते श्रुतौ न उक्तमस्ति, नाम यावन् द्वेषः अस्ति तावत् फलं तस्य यः द्वेषः अस्ति तदर्थं स्वस्य पापं तु जायते एव, अन्यस्य पापं सः तदेव तत्पापमेव इतः आगच्छति। वस्तुतः विद्यास्तुति प्रकर्षसिद्धिरेव अत्र फलम्, अर्थवादः एव, नाम स्तुत्यर्थमेव तत् क्रियते, अन्ये तत् स्वीकुर्वन्ति इति। कौशीतकीश्रुतौ केवलं हानमात्रं श्रूयते, न ताण्ड्यश्रुतौ हानमात्रं श्रूयते, तत्र उपायनम् उपसंहर्तव्यं न वा इति। तत्र श्रुतौ न उक्तम् अन्ये उपयन्ति इति, अतः न उपसंहर्तव्यम् इति। एवं विद्यान्तरगोचरत्वाच्च न उपसंहर्तव्यम् इति। यथा एकस्यां शाखायां श्रूयमाणम् उपासनाङ्गम् अन्यत्र शाखायाम् अश्रूयमाणमपि तच्छेषत्वेन स्वीक्रियते, तथा अत्र न सम्भवति इति। अत्र सगुणनिर्गुणत्वेन उपासनानां भेदः अस्ति, ऐक्यं नास्ति इति। ताण्ड्यश्रुतौ अस्य ब्रह्मज्ञानिनः पुण्यं पापं सर्वं नष्टं भवति इति उक्तम्। एवम् आथर्वणिकश्रुतौ अपि तदेव उक्तं। कौशीतकीश्रुतौ तावत् अस्य पुण्यं पापम् अन्ये स्वीकुर्वन्ति इति। तत्र सा श्रुतिः सगुणब्रह्मविद्यायां पठिता अस्ति। ताण्ड्यश्रुतिः आथर्वणिकश्रुतिश्च निर्गुणब्रह्मविद्यायां पठिता इत्यतः उपासना ऐक्यं नास्ति इत्यतः विद्यान्तरगोचरत्वात् यत्र हानमात्रं श्रूयते तत्र उपायनं नैव उपसंहर्तव्यम् इति। यथा उपायनं हानम् उपस्थापयति, नाम यत्र उपायनमात्रम् उक्तं तत्र हानमपि उपसंह्रियते, तद्वत् हानम् उपायनं हानेनापि उपायनम् उपसंह्रियते इति उच्यताम् इति चेन्न, तथा न सम्भवति। अत्र हानम् अन्यकर्तृकम् उपायनमपि अन्यकर्तृकम् इत्यतः कर्तृभेदादेव
एवं हाने जाते उपायनमपि अवश्यं स्वीकर्तव्यम् इति नियमः नास्ति। उपादानं स्वीकारः इति, अन्येन तत् स्वीकारः। अतः अवश्यं भावित्वं तु नास्ति इत्यतः हानमात्रं यत्र श्रूयते तत्र उपायनं नैव उपसंहर्तव्यम् इति इत्येतावान् पूर्वपक्षः। तत्र सिद्धान्तत्वेन सूत्रस्य आरम्भः हानौ तु उपायनशब्दशेषत्वात् कुशाच्छन्दस्तुत्युपगानवत् तदुक्तम् इति। तत्र श्रुतिवाक्यम् उक्तं खलु विषयः, श्रुतिवाक्यं विषयः इति उक्तं खलु। तत्र कस्य कर्मणः विषये, आरब्धकर्मणः उक्तं खलु आत्मज्ञानप्राप्त्युत्तरमेव एतत् विद्वद्विषयिका मुक्त्यानन्तरं विद्यमानानि पुण्यपापानि इति खलु। प्रारब्धं कर्म एव ज्ञानस्य एतादृशं वैशिष्ट्यमस्ति। ज्ञानेन तत्कृतं पुण्यं पापं सर्वमपि नश्यति। पुनः तत्रैव वैशिष्ट्य उपपादनार्थं श्रुतौ अन्येपि तत् ये सुहृदः भवन्ति ते अपि स्वीकुर्वन्ति इति स्तुत्यर्थं तथा उक्तमस्ति। एवं रूपेण तस्य स्तुतिप्रकर्षसिद्ध्यर्थम् अन्यत्रापि यत्र हानमात्रमुच्यते तत्रापि उपायनम् उपसंहर्तव्यं वा न वा इत्येव विचारः। नाम अस्य स्तुतिप्रकर्षः सम्पादनीयः इदानीं। हानमुच्यते चेत् प्रारब्धकर्मणः एव। तर्हि सः नैव जीवेत् खलु। एकवारं साक्षात्कारः जातः चेत् सर्वं नष्टं। सः विदेहमुक्तिपर्यन्तं तत्र मध्ये अन्तरमस्ति खलु। ज्ञानेन यद् सञ्चितं नश्यति तस्यैव। तर्हि इदानीं सञ्चितस्य विचारः। सञ्चितकर्मणां विषये इदानीं हानोपायनं प्रारब्धकर्म तु भोक्तव्यः एव। सूत्रं हानौ तु उपायनशब्दशेषत्वात् कुशाच्छन्दस्तुत्युपगानवत् तदुक्तम् इति। हानौ अत्र तु शब्दः कैवल्यार्थकः। केवलहानौ श्रुतायाम् उपायनम् उपसंहर्तव्यमेव। कुतः इत्युक्ते उपायनशब्दशेषत्वात्। तत् सुकृतदुष्कृते विधूनुते तस्य प्रिया ज्ञातयः सुकृतमुपयन्त्यप्रिया दुष्कृतम् इति कौशीतकीरहस्ये हानसन्निधौ श्रूयमाणस्य उपायनशब्दस्य हानं प्रति शेषत्वावगमात् यत्र हानमात्रं श्रुतं तत्रापि उपादानं स्वीकर्तव्यमेव, उपसंहर्तव्यमेव इति। अत्र प्रश्नः आयाति, अत्रैव क्वचित् समीपे पठितस्य पूर्वं तत्र शेषत्वेन स्वीकारः सम्भवति, अन्यत्र क्वचित् शाखायां स्वीकृतम्, अन्यत्र विद्यायां यदुक्तं तस्य वाक्यस्य अन्यत्र शाखायां शेषत्वेन स्वीकारः कथम् इति। तत्र शाखान्तरगतोपि विशेषः शाखान्तरे अपेक्षितः उपसंहर्तव्यः इत्यत्र दृष्टान्तः प्रदर्श्यते सूत्रे एव, कुशाच्छन्दस्तुत्युपगानवत् इति। कुशा वानस्पत्याः इति भाल्लविश्रुतौ एवं सामान्यवाक्यं श्रूयते। तत्रैव अन्यत्र शाखायां कौशीतकीश्रुतौ शाट्यायनिश्रुतौ औदुम्बर्यः कुशाः इति श्रूयते। अतः एवं विशेषश्रवणात् उदुम्बरवृक्षविकाराः एव कुशाः इति एवं रूपेण अर्थः निश्चीयते। अन्यत्र शाखायां विद्यमानोऽपि विशेषः अत्र स्वीक्रियते इति।
एवं छन्दोवत् षोडशिनः पात्रविशेषस्य ग्रहणसमये तत्र पुरोडाशादिकं संस्थाप्य षोडशिनः ग्रहणं कृत्वा देवानाम् असुराणां च स्तवनं कर्तव्यम् इति विधिरस्ति। तत्र छन्दोभिस्तुवते इति एकत्र श्रुतिरस्ति। तत्र आदौ देवानां स्तवनं कर्तव्यं वा उत असुराणां कर्तव्यं वा इति संशये प्राप्ते अपरत्र देवच्छन्दांसि पूर्वाणि इति पौङ्गिश्रुतिः तत्र देवच्छन्दसां पूर्वत्वं विधीयते इत्यतः यत्र सामान्यवाक्यं पठितं छन्दोभिस्तुवते इति तत्र देवस्तवनमेव पूर्वम् आदौ कर्तव्यम् इति एवं रूपेण निश्चीयते। एवं षोडशिनः पात्रविशेषस्य ग्रहणं कदा कर्तव्यम् इति कालविशेषस्य अप्राप्तौ अन्यत्र आर्चश्रुतौ समयाध्युषिते सूर्ये इति श्रुत्या उदयसमाविष्टे सूर्ये षोडशिनः पात्रविशेषस्य ग्रहणं कर्तव्यम् इति ज्ञायते। एवं रूपेण अन्यत्र विद्यमानस्य अन्यत्र स्वीकारः दृश्यते। एवम् अन्तिमम् उपगानवतु इति ऋत्विजः उपगायन्ति इति सामान्यवाक्यमस्ति। तत्र तत् सामान्यवाक्यम् अन्यत्र नाध्वर्युरुपगायति इति विशेषवाक्यश्रवणात् अध्वर्युवर्जिता ऋत्विजः उपगायन्ति इति तत् सामान्यवाक्यम् अध्वर्युवर्जिता ऋत्विजः उपगायन्ति इत्यर्थपरतया एव निश्चीयते। एवं रूपेण अन्यत्र विद्यमानं निषेधवाक्यं नाध्वर्युरुपगायति इत्यादि रूपेण यत् निषेधवाक्यमस्ति तदपि अन्यत्र शेषभूतं भवति इति एवं रूपेण दृश्यते इत्यतः हानौ अपि उपायन शाखान्तर्गतः उपायनशब्दः शेषभूतः भवति इति। अतः यत्र यत्र हानशब्दः श्रूयते तत्र सर्वत्रापि उपायनम् उपसंहर्तव्यमेव इति सिद्धान्तः। एवं रूपेण इदं प्रथमं वर्णकं। द्वितीयं वर्णकं पुण्यपापे विधूनुते इति श्रुतिरस्ति। तत्र विधूननं किं हानम् उत फलतः चालनम् इति विचारः संशयः। तत्र हानमेव अभिप्रेतम् इति निर्णेतुम् इदमधिकरणम् आरब्धम्। हानौ तु उपायनशब्दशेषत्वात् कुशाच्छन्दस्तुत्युपगानवत् तदुक्तम् इति। अत्र विधूननम् इत्यनेन हानमभिप्रेतं वा फलतः चालनमभिप्रेतं वा इति संशयः। तत्र पूर्वपक्षिणा अयमाशयः ध्वनिकम्पने इति धात्वर्थमनुसृत्य विधूननशब्दस्य फलतः चालनमेव अभिप्रेतम् इति। अमूर्तयोः पुण्यपापयोः मुख्यचालन असम्भवात् सुखदुःखयोः अजननमेव चालनमेव विधूननशब्दार्थः इति। नाम स्वकार्य अजनकत्वम् इति चालनम् इत्यस्य अर्थः। स्वकार्यजनने असमर्थं भवति। यदा पुरुषः ब्रह्म प्राप्नोति तदा तद्गतं पुण्यं पापं स्वकार्यजनने असमर्थं भवति, फलं प्रतिबध्नाति इति पूर्वपक्षिणामाशयः। सिद्धान्ते तु विधूननं नाम त्यागः एव, हानमेव इति। यदि द्वितीयवर्णके उपायनं नास्ति, विषयः भिन्नः। उपायनशब्दशेषत्वात् हानमेव स्वीकर्तव्यम् इति द्वितीयं वर्णकम्। अन्यत् स्वीकुर्वन्ति तर्हि सः एव सिद्धान्तः। अन्येषां कृते गच्छति एव इति न गच्छत्येव इत्युक्ते वस्तुतः गच्छति इति न। सर्वत्र एवं तस्य स्तुतिः क्रियते इति। ब्रह्मज्ञानस्य स्तुतिः क्रियते सर्वत्र। स्तुतिः क्रियते, उपायनम् उपसंहर्तव्यम्। श्रुतौ तदुपसंहर्तव्यम् इति। यत्र हानमात्रं श्रूयते उपायनमपि तत्र उपसंहर्तव्यं, तत्र गच्छति।
अन्ये तत् स्वीकुर्वन्ति इति। केवलम् अर्थवादत्वेन न इति। अर्थवादः इति। फलं तदेव उक्तं, विद्यास्तुति प्रकर्षसिद्धिरेव फलम् इति। तृतीयपादस्यापि तदेव उद्देश्यं, परापरब्रह्म उपासना गुणसङ्कीर्तनम्। विधूननशब्देन फलतः चालनमेव यदि स्वीक्रियते, फलप्रतिबन्धनमेव यदि उच्यते, तदानीं सुकृतदुष्कृतहान्यसिद्धिः भवति। नाम सुकृतं दुष्कृतं तत्रैव भवति, फलं न जनयति इति उक्तं स्यात्। अतः तस्य विदुषः ब्रह्मज्ञानिनः प्रियाप्रिय असंस्पर्शः न सिद्ध्येत्। अतः विधूननशब्देन हानमेव स्वीकर्तव्यम् इति। असंस्पर्श संस्पर्श सर्वदा तत्रैव भवति खलु, भर्त्सितबीजवत् फलं न जनयति। असंस्पर्शः संस्पर्शः एव सिद्ध्यति, सर्वदा तत्रैव भवति। संस्पर्शः इष्टः, प्रियाप्रिय असंस्पर्शः न सिद्ध्येत्। पूर्वपक्ष तथा स्वीकारे, फलतः चालनम् इति स्वीकारे। अतः हानमेव अभिप्रेतम् इति। हानौ तु शब्दः एवकारार्थकः, हानौ एव विधूननशब्दः विधूननम् उक्तम् इति। स्वरूपतः हानम् अस्ति, फलं न ददाति इति न अर्थः, अपि तु नष्टमित्येव। कुतः इत्युक्ते उपायनशब्दशेषत्वात् इति। यत्र उपायनशब्दसन्निधौ विधूननम् उक्तमस्ति, तत्र उपायनशब्दशेषत्वेनैव विधूननम् उक्तम् इत्यतः यत्र यत्र हानं यत्र विधूननम् उक्तं तत्र सर्वत्रापि उपायनशब्दशेषत्वम् अङ्गीकर्तव्यं, तेन विधूननशब्देन हानमेव सिद्ध्यति इत्युक्ते कौशीतकीश्रुतौ तत् सुकृतदुष्कृते विधूनुते, तस्य प्रिया ज्ञातयः सुकृतमुपयन्त्यप्रिया दुष्कृतम् इत्यस्ति। अन्ये तदुपयन्ति इत्युक्ते विद्वत्कर्तृकं पुण्यपापयोः प्रहाणम् आवश्यकं। हानं विना तत्र न नश्यति चेत्, तस्य नाशः न भवति चेत् अन्यैः तत् स्वीकारः न सम्भवति इत्यतः उपायनशब्दशेषत्वात् विधूननशब्दस्य हानमेव अर्थः इत्यायाति। अतः यत्र यत्र विधूननशब्दः अस्ति तत्र सर्वत्रापि हानमेव अभिप्रेतम्। कुतः इत्युक्ते उपायनशब्दशेषत्वात्। नाशः भवति चेत् अन्यैः स्वीकर्तुं शक्यते, नाशं विना अन्यैः स्वीकारः न सम्भवति। तदत्र नश्यति चेत् अन्यैः स्वीकारः। नाम इतः अपगच्छति इति, अपगच्छति इत्याशयः। तत्र उदाहरणं पूर्ववदेव कुशाच्छन्दस्तुत्युपगानवत् इति। अन्यत्र पठितमपि अन्यत्र स्वीक्रियते इत्यतः अत्रापि यत्र हानमात्रं श्रूयते तत्रापि उपायनम् उपसंहर्तव्यं, विधूननशब्दस्य हानार्थकत्वमेव इत्याय। नाशः इत्येव स्वीकर्तव्यं, त्यागः इति न। त्यागः चेत् कुत्र गच्छति? अस्ति इत्यर्थः। त्यागः इत्युक्ते अस्ति, कुत्रापि गतम्। तदानीं पुनः प्रश्नः भवति, कुत्र गतं सः? वस्तुतः तत्तु वस्तुतः नास्ति इति उक्तं। वस्तुतः नाशः भवति। अत्र स्तुतिसम्पादनार्थं तत्र तस्य हानं भवति, अन्ये तत् स्वीकुर्वन्ति इति उक्तं। वस्तुतस्तु नाशः एव भवति। नाशः एव भवति, संस्पर्शः अपि न भवति। स्वरूपतः एव नाशः, स्वरूपतः नाशः एव भवति। त्यागः न। अत्र स्तुतिप्रकर्षसिद्ध्यर्थम् इति। अतः अनेन किं सिद्धम् इत्युक्ते, लोके किञ्चित् प्रशिक्षणं प्रदत्तं भवति यत् ब्रह्म उपासने निरतस्य मुमुक्षोः भगवदुपासने निरतस्य वा कदापि निन्दादिकं न कार्यम्।
अत एव नियमोऽप्यागतः न कस्यापि निन्दा विधेया इत्यादि। अतः तस्मादात्मज्ञं ह्यर्चयेत् भूतिकामः इति। तस्मादात्मज्ञं ह्यर्चयेत् भूतिकामः। भगवतः अपराधापेक्षया तस्य अपराधः वस्तुतः